ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 17 श्लोका 3। त्वन्मोहिते पितरि त्वन्मोहिते पितरि त्वन्मोहिते पितरि त्वन्मोहिते पितरि पश्यति दारवश्ये पश्यति दारवश्ये त्वन्मोहिते पितरि पश्यति दारवश्ये त्वन्मोहिते पितरि पश्यति दारवश्ये। दूरं दुरुक्ति निहतः दूरं दुरुक्ति निहतः सह गतः निज अम्बां सह गतः निज अम्बां सगतो निजाम्बां सगतो निजाम्बां। दूरं दुरुक्ति निहतः सगतो निजाम्बां दूरं दुरुक्ति निहतः सगतो निजाम्बां। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्ति निहतः सगतो निजाम्बां त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्ति निहतः सगतो निजाम्बां। सा अपि स्वकर्मगति सन्तरणाय पुंसां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं त्वत्पादमेव शरणं शिशवे शशंस त्वत्पादमेव शरणं शिशवे शशंस त्वत्पादमेव शरणं शिशवे शशंस। सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंसः। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्ति निहतः सगतो निजाम्बां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्ति निहतः सगतो निजाम्बां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्ति निहतः सगतो निजाम्बां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस। त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्ति निहतः सगतो निजाम्बां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस।